श्रीमदवाकण सुंदरकांडम एक सर्ग मारुति जानक्यागृहित सन्देशों रासबल पर, परीक्षारूप कार्यमशिष्ट मनम तुप उपा, उपाय प्रमदावन भंजन निश्चि तदक

विनि, विनिष्चय विनिष्चये कर्षिदिके इहोप पद्यते हत प्रवीरा शरणे तुराक्षसाः कतंज कतञ्चिति ईयुत् कतञ्चिदीर्य यदि दिहा दि, कार्य कर्मणि निर्वृत्ते यो बहुन्यपि साधयेत् पूर्व कार्य विरोधेन स कार्यं कर्तुम् अर्हति साधको हेतुः स्वल्प, स्वल्प स्वल्पस्यापि कर्मणः यो यो ह्यर्थं बहुधा वेद स समर्थोऽर्थसाधवे साधने इह इहैव तावत् कृतनिश्चयो ्रजेय अद्य प्लवगेश्वरालयं परात्मसम्मर्दविशेषतत्ववित् ततः कृत कृतं स्यान्म भर्तृशासनं कथं नु कथं नु कलद्व कल् भवेत् सुखागतं प्रसह्य युद्धं मम राक्षसैः सह तथैव क्लवात्मबलम् स्वल्पात् स्वल्वात्मबलं च सारवत् सानयेन्मां चरणे दशाननः तथैव कल्वात्मबलं च सारवत् समानयेन्मां चरणे दशाननः ततः समासाद्यरणे दशाननं समन्त्रिवर् वर्गं सबलं य सयायिनं हृदि स्थितं तस्य मतं बलं सुखेन मत्वाहमितः पुनर्व्रजे इदमस्य नृशंसस्य नन्दनोपमतु मुत्तमं नन्दनोपममुत्तमं वनं नेत्रमनःकान्तम् नानाद्रुमलतायुतम् इदं विद्वसमि विध्वं सयिष्यामि शुष्कं वनमिवानलकः इवानलः इदं विद्वं विद्वंसयिष्यामि शुष्कं वनमिवानलः अस्मिन् भग्नि ततः कोपं करिष्यति स रावणः ततो महत् शाश्वमहारथद्विपम् बलं समानेष्यति राक्षसादिपः त्रिशूलकाल कालाय स ततो महद्युद्धमिदं भविष्यति अहं च तैः संयति चण्डविक्रमैः समेत्य रक्षोभिरभङ्गविक्रमः निहत्य तद्रावणचोदितं बलम् गमिष्यामि हरीश्वरालयं ततो मारुतवत् क्रुद्धो क्रुद्धो मारुक्रमः ऊर्वेगेन महता द्रुमान् क्षेप्तु मथारभं ततस्तद् हनुमान् वीरो मत्ता द्विजसमाहुष्टं नाना द्रुमलतायुतं तद्वनं मतितैर्षै भिन्नैश्च सलिलाशयैः पर्वताग्रैश्च बहुधानाशकुन्तविरुतैः प्रभिन्न सलिलाशतै सलिलाशयैः ताम्रै किसलयैः का क्लान्तैः क्लान्तद्रुमलतायुतैः न बभौ तद्वनं तत्र दावानलहनं दावानलहतं यथा व्याकुला वरना तेजुविह्वल इव ता लताः लता गृहैश्चित्रगृहैश्च साधि साधितै व्यालैर्मृगैरति रव रवैष पक्षिभिः शिला गृहैरुन्मतितैस्तता गृहै प्रण प्रणष्टरूपं तदभून् महद्वनम् सा विह्ल साविख्ल, प्रताना वनस प्रताना जाता दश दशास्य प्रमदा

युयुत्सुरेका युयुत्सुरेको बहुवीर महाबलेहि श्रिया ज्वलंस्त अस्तोरणमाशित मा, कपिहि इत्याशे श्रीमद् रामायनी वाल्मिकीय आदिकाव्ये सुंदरकाण्डे एकचत्वारिंशह सर्गः